తిరుమల తిరుపతి దేవస్థానములు శ్రీ వెంకటేశ్వర రికార్డింగు ప్రాజెక్టు సమర్పణ. శ్రీ పారమాత్మికోపనిషత్తు. ఓం నమో వెంకటేశాయ. శ్రీ వికనస మహాగురవే నమః. భగవదారాధన భగవంతుడే నిర్వహించడానికన్నట్లు విఖనసముని విష్ణు మానసపుత్రుడై అవతరించినాడు. చతుర్భుజాలతో, శంఖచక్రాలతో, వరదాభయ ముద్రలతో విఖనసులు సాక్షాత్తు విష్ణుమూర్తిని పోలినారు. వేదాలలోని అర్థాలను ఖననం చేసిన ఆ మహానుభావుని బ్రహ్మవాదులు విఖనుడు అని వ్యవహరించినారు. ఆ విఖనుని హృదయం నుండి ఆవిష్కరింపబడిన విష్ణు పూజా విధానం వైఖానస ఆగమంగా ప్రసిద్ధిని పొందినది. మరీచి, భృగు, కశ్యప, అత్రి మహాశయులు విఖనస మహర్షి అంతేవాసులై వైఖానస ఆగమాన్ని సూత్రబద్ధంగా ప్రామాణిక విలువలతో వ్యాప్తి చేసినారు. ఆనంద నిలయుడైన వెంకటరమణుడు తన పూజా విధానానికి ఈ వైఖానస ఆగమాన్ని కట్టుదిట్టం చేసి ఆ ఆగమ ప్రయోగ సౌందర్యాలకు నిత్యము మురిసి పరమానంద రసాంబుధిలో ఒలలాడుతాడు. శ్రీ పారమాత్మికోపనిషత్తు శ్రీ వైఖానస భగవత్ శాస్త్రానికి సంబంధించినది. 11 అనువాకాలతో 105 మంత్రాలలో నిక్షిప్తమైన ఈ ఉపనిషత్తు విష్ణువును పరమాత్మగా నిర్దేశించినది. పరంధాముని స్వరూప వైభవ కళ్యాణ గుణాలను ప్రతిపాదించే ఈ పారమాత్మికోపనిషత్తు శరణాగతి ధర్మాన్ని ప్రబోధిస్తుంది. పరా, వ్యూహ, విభవ, అంతర్యామి, అర్చా స్వరూపాలలో విలసిల్లే పరంబ్రహ్మ పరంజ్యోతి ఈ సకల చరాచర సృష్టిని ఆలించి లాలించి పాలించే దివ్యతత్వం. ఆ పరమాత్మ తత్వాన్ని అనుభవ సత్యంగా నిత్యంగా నిలిపిన ఈ పారమాత్మిక ఉపనిషత్తు ఇహంలో ఆయురారోగ్య ఐశ్వర్యాలను కలిగించి పరంలో పరమాత్మ సాయుజ్యాన్ని ప్రసాదిస్తుంది. హరి ఓం శ్రీనివాస పరబ్రహ్మణే నమః. శ్రీమద్విఘనస మహాగురవే నమః. పారమాత్మీకోపనిషత్ ప్రారంభః. జయతు జగదశేషం రంజయన్నంజనాద్రౌ శుభగుణ విభవేన శ్రీమతా విగ్రహేణ అనుకలమనుకంపోద్వేలయా లీలయా చ శుచిపరిషది పుంసాం ఉత్తమశ్రూయమాణః శేషాద్రిశిఖరరత్నం త్రిభువన దురితాంధకారమార్తాండం భక్తజన పారిజాతం వందే శ్రీవేంకటేశమఖిలేశం శ్రీవేంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. శ్రీవేంకటాద్రినిలయః కమలా కాముకః పుమాన్ అభంగుర విభూతిర్నః తరంగయతు మంగళం. శ్రీలక్ష్మీవల్లభారంభాం విఘనో మునిమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. వందే విఘనసం సాక్షాత్ ధాతృమూర్తిమృషిం పరం భృగ్వాదిమునిస్రష్టారం సూత్రరత్నప్రవర్తకం. నారాయణః పితా యస్య యస్య మాతా హరిప్రియా భృగ్వాదిమునయః పుత్రాస్తస్మై శ్రీగురవే నమః. అఖండమండలాకారం వ్యాప్తం येन చరాచరం తత్పదం దర్శితం येन తస్మై శ్రీగురవే నమః. శృతిస్మృతినదీపూర్ణం శాస్త్రకల్లోలసంకులం విష్ణుభక్త్యుదకం శుద్ధం వందే శ్రీవిఘనోర్ణవం. హరి ఓం. పారమాత్మిక ప్రథమోనువాకః. ఓం విష్ణుः సర్వేషామధిపతిः పరమः పురాణः పరో లోకానామజితో జితాత్మన్ భవతే భవాయ స్వాహా. సుసూక్ష్మः సార్వः సర్వేషామంతరాత్మా తస్థుస్తస్థుషాం జంగమో జంగమానాం విభుర్విభూణాం విభవోద్భవాయ స్వాహా. జ్యోతిర్వా పారమాత్మికం సార్వం విశ్వభవం భవాయ ప్రభూతం ప్రాహిణ్వన్. परम्पराय सुकृतं कृताय तस्मै वराय ईशिषे स्वाहा। ईशो यस्मात् विततं वितत्य कङ्कन्धृतं कामहुतो जुहोति ककुदं ककुच्छित्वा भूयः पराय स्वाहा। रायामीशो रहितो भरन्त्यैरां रां वहन्त्या आहितः रायां पतिं रां रां धरते धरित्र्यै रां वहतोद्वहाय स्वाहा। यो ब्रह्मशब्दः प्रणवप्रधानः शब्दः शब्दान्तरात्मा नित्यो वियत्तः प्रतरं प्रकामम् प्राजापत्यं प्रतरं प्रकुर्वन् भूयो भूत्यै अचरञ्चराय स्वाहा। यो वा त्रिमूर्तिः परमः परश्च त्रिगुणं जुषाण सकलं विधत्ते त्रिस्त्रिस्त्रिधात्मा त्रिधा त्रिधा वा विदधे समस्तं त्रिधा त्रिरूपं सकलं धराय स्वाहा। यद्वा कृतममृतं चराणां यत्सर्वनिष्ठमजरं समस्तं यत्पश्यमानमात्माभिजुषाणमन्तः सुषुप्त्या अभिगम्यमानाय स्वाहा। कङ्कोशमङ्गे कुशलं निधाय सा कृतं कृण्वते ग्रैदं सुकान्तम् ककुत्वते कामचरञ्चराय स्वाहा। यं यज्ञैर्मुनयो जुषन्ति यं देवाः परमं पवित्रं भविष्यन्त्यार्तिषु प्रणता प्रधानाः यं सूरयो जपन्तो योगिनः सूक्ष्मै सुप्रदर्शनैः पश्यन्तीश्वराय स्वाहा। द्वितीयोऽनुवाकः। यो वागविष्ठः परमप्रधानः पदं वा यस्य सत्त्वमासीत् यस्योपरि त्वं मुनयोऽनुपश्यन्ति तस्मै मुख्याय विष्णवे स्वाहा। यो वा वायुर्द्विगुणोऽन्तरात्मा सर्वेषामन्तश्चरतीह विष्णो सत्त्वं देवान् मनुष्यान् परिसञ्जीवसे स्वाहा। त्वमग्ने त्रिगुणो वरिष्ठः परं ब्रह्म परं ज्योतिः सर्वेषां त्वं पालनाय हुतममृतं वहिष्यसे स्वाहा। त्वं जीवस्त्वमापः सर्वेषां जनिता त्वमाहारः त्वं विष्णो श्रमापनुदाय चतुर्गुणाय स्वाहा। भूमेर्वितन्वन् प्रतरन् प्रकामः पोपूयमानः पञ्चभिः स्वगुणैः प्रसन्नैः सर्वाणि मां धारयिष्यसि स्वाहा। मनस्त्वं भूत्वा प्रतरन् प्रतोऽग्रे त्वत्तो भूतं सम्भावयिष्यसि सर्वेषां कायानामर्हमर्हते स्वाहा। त्वं बुद्धिर्भूतानामन्तरात्मा पुण्यवतां पुण्येषु सज्जमानः त्वं बुद्ध्या विचिन्वमानः पुण्यरूपाय स्वाहा। यः सूक्ष्मान् सञ्चरमाणान् भावाभावान् भव्याभव्यान् कुर्वन्नात्मीयममितो धुनोति धुरं वहिष्यसे स्वाहा। यस्य वा भयात् भगवानुत्तस्थे स्वयं सूर्यः सत्यं कालं वहमानः यस्मात् तेज आत्मीयं कृत्वा सर्वानस्मान् पालयिष्यसि स्वाहा। यं त्वां सर्वं पालनायाभिभूतं देवाः सर्वे पश्ये विचरन्ति ते देवास्त्वमेव सर्वे माया मायैषा ते स्वाहा। तृतीयोऽनुवाकः। यस्त्वं भूत्वा पर्जन्यो बिभेति रन्ध्रे प्रजाभिराकृष्यमाणः सत्यं कालं व्रतेन पालयन् ह्लादयिष्यसे स्वाहा। कामो भूत्वा प्रजानामन्तरास्थित सर्वान् लोकान् ह्लादयन् जीवमानः सन्दर्पणाय हरये पराय स्वाहा। अङ्गादङ्गादनुप्राविशत् सर्वान् लोकान् संरक्षणाय यो वा वसं देवो मातरिष्वा स योऽस्माकं भूत्यै भूतये स्वाहा। यो मोहयन् भूतानां सर्गादिरक्षणाय यः सङ्कोचः सङ्कोचनाय भवतात् स्वाहा। यो वा दशात्मा उपरि स्पृशन् वा देवानां ज्योतिर्ज्योतिषामुत्तरः स्वयं वा स्पृशन् ज्योतिर्ज्योतिषे स्वाहा। यो ब्रह्मा ब्रह्मविदामात्मा स्यात् आत्मचक्षुषां भूतिर्भूतिमतां सुकृतं कृताय स्वाहा। सारस्वतो वा एष देवोऽयं न वाहयः पारमात्मिकः भयो भयो वा सर्वं सन्धुषे स्वाहा। यो वा परं ज्योतिः परं सन्दधानः परमात्मा पुरुषं सञ्जनयिष्यसे स्वाहा। यो दोषश्चतुरश्चतुर्थश्चतुरः पदार्थान् सर्वं लोकस्य सन्दधान स ते सत्त्वमादधानाय स्वाहा। यस्यैता ब्रह्ममूर्तयो बृहद्ब्रह्माणं ब्रह्म आदधानः यं ब्रह्म ब्रह्मगुप्तये परम्पराय स्वाहा। चतुर्थोऽनुवाकः। वाको वा अनुवाको वाकं वाकं सञ्जुषमाणः देवस्वस्वं स्वगुप्तये स्वयं ज्योतिषे ज्योतिषे स्वाहा। द्वावेतौ पक्षी अचरञ्चरन्तौ नाधुरं व्यधुनीते यश्चैकं भुनक्ति भोक्त्रे स्वाहा। यो वा आयुः परमात्मानं मीडुषः पारम्पर्यात् परः परायणः परो लोकानां परमादधानः परतः पराय स्वाहा। यो वा तेजस्तेजसां तेजस्तेज आदधानः सत्यस्तेजस्तेजसां तेजस्तेज तेजसे स्वाहा। सह सम्पाजास्त्वमाशिषमाशीर्भूता भूतम् आशिषमाशीराशीराशिरनुभूमि स्वाहा। यो वा संयोगः सञ्जुषमाणः सन्धुः सन्धुक्षणानां संयोगं सन्दधानः पुण्यः पुण्यानां पुण्याय स्वाहा। सहस्रं वा यस्यैव वितानमादधान सहस्रं वा आशिषः सासिका सहस्रं यस्य वै सासिका सहस्रं सहस्राय स्वाहा। स्वातिगा गुप्तयो गुप्तिः सत्यं सत्यानां सात्वं पदं तत्सत्त्वं सत्त्वमासीत् सात्वं सात्वं वै सात्वमादधानाय स्वाहा। सत्त्वं वा उद्रेकमासीत् यत्सत्त्वमुभयोरनुगोप्ता तत्सत्त्वं सत्यं पदाय सत्याय स्वाहा। सत्यो ज्योतिः सत्यान्तरात्मा सत्योद्योगः सत्यः सत्कर्मा सत्यं सत्यवितानमासीत् सत्यसत्याय स्वाहा। पञ्चमोऽनुवाकः। सत्यः सत्त्वं पुण्यमासीत् पुण्यो वा दैविकम् सत्यं सत्त्वमार्षं सत्यं सत्त्वं सत्पथाय स्वाहा। सत्यो ज्योतिः सत्त्वं प्राणः सत्त्वाधारः सत्त्वसन्धानः सत्यः सत्त्वं प्रकाशं ज्योतिर्ज्योतिषे स्वाहा। कामीमुमामीशिषमीशिषः सत्यमीशिषमीशिषाणां तत्सत्यं सत्यरूपं सत्यं सत्याय सन्दधानाय स्वाहा। आरणी वा आरन्द आवारन्दो अयमारन्दः मारन्द आनन्दते स्वाहा। तत्सत्त्वो वा विष्णुरुद्योगः सूर्योगो वा विष्णुर्विशत् विश्वं विश्वं सन्दधानस्तद्विश्वं विष्णवे विश्वरूपाय स्वाहा। तद्भूद्भूस्थं भूस्थो वा विश्वरूपस्तद्भूः प्राणः सङ्ख्यातः भूर्भूरासीत् भूरसि भुवोऽसि सुवरसि भूर्भूतये स्वाहा। आपो वा आप आपोऽन्तरात्मा यो वेदो वेदानामाधारः वेदान्तरात्मा सरसो रससङ्ख्यातो रसं रसमासीत् रसाय स्वाहा। त्रयीवा कामं त्रयीमयं त्रिगुणं त्रेतात्मकं त्रीवा ज्योतिस्त्रिगुणं त्रिगुणात्मकं तस्मै त्रेताग्नये त्रिगुणाय स्वाहा। द्वौ वा मुख्यौ मुख्याधारौ ससुखौ सानन्दौ सस्मेरौ स्मेरायतौ सानन्दमानन्दते स्वाहा। सेकैकः साधारः साधिष्ठानो नाधिष्ठानः कङ्कं पदे पदे पातः पादाय पादिते स्वाहा। षष्ठोऽनुवाकः। स्वयमादिः सर्वान्तरात्मा देवः स स्वयं क्रीडात्मकमवासृजत् यः स्वयं लोकमवधारमवधारयन् स्वाहा। यः स्वयं सृष्टमात्मना गुप्तमनुसंवितानम् अचरञ्चरन्तम् स्वयं क्रीडं क्रीडयन् क्रीडान्तरमनुप्राविशत् स्वाहा। स्वौजसा सर्वमादधाति यः पापीयांसम् अनुपदमाहिगुंसत् सुपुण्यं पुण्यात्मकं पुण्यवितानन्दाधार देवाय स्वाहा। क्ष्मामेकां सलिलावसन्नां श्रुत्वा स्वनन्तीमनुसुपतन्तीं स्वयं भूत्वा वराहो वरबुज्जिहार तस्मै देवाय सुकृताय पित्रे स्वाहा। यः कुन्दरमाणः कुन्धरान् कुन्धरतामित्यवोचत् तां सानुमतो विदधत्स्वतेजसा तस्मै वरिष्ठाय वरदाय पित्रे स्वाहा। यो वा प्रथां प्रस्खलन्तीं प्रमृज्यामृजाङ्गीं य ऊर्वोरुपदधात् तस्मै मुख्याय वरदाय पित्रे स्वाहा। याङ्गामुशन्तीमुशनाभिपूर्णामारक्तनीलाम् अमृतां व्रजन्तीम् आलालयन् लालितकङ्कणान्तां तस्मै प्रजेशाय वरदाय पित्रे स्वाहा। प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्तेजुहुमस्तन्नो अस्तु वयग्स्याम पतयोरयीणागि स्वाहा। यो दूर्धुरं दूर्धुरं धूर्वराणां सुधूर्धूरसि धूर्धुराणां धूरसि धूर्वङ्गमे स्वाहा। यो वा व्यहिंसीज्जरया जरन्तं तन्दैत्यमुख्यममृतात्मरूपं सुखुरं खुराणां किञ्चित् स्वनन्तं तस्मै नृसिंहाय सुरेश पित्रे स्वाहा। सप्तमोऽनुवाकः। तपोनिधिं तपसां रयिन्दं रयिमायुरङ्गं व्यसनौघहिंस्रं साशिश्वसन्तं सवने सवित्रे तस्मै सुरेशाय सुरवृन्दकर्त्रे स्वाहा। यो वा नृसिंहो विजयं बिभर्षि राराजिमन्तं रयिदं कवीनां सराजिमन्तं सजयं सहस्रं तस्मै सुयन्त्रे सुषेवधये सेवधये स्वाहा। रयिः ककुत्मात्मिदधद्विनष्टं रयिमद्विधानम् तस्मै ककुत्रे विकटाय पित्रे स्वाहा। राकामहगुं सुहवागुं सुष्टुतीहुवे शृणोतु नः सुभगा बोधतुत्मना। सीव्यत्वपः सूच्याच्छिद्यमानया ददातु वीरगुं शतदाय मुख्यग् स्वाहा। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरो नामानि कृत्वाभिवदन् यदास्ते स्वाहा। दिग्दोषायस्य विदिशस्वकर्णौ यौरासवक्त्रमुदरन्नभो वा साशिष्मवाया स्वयमापदन्तं तस्मै वरत्रे वरदाय कस्मै स्वाहा। पद्मास्य वक्षाः परमस्सु पुण्यः पद्माजनित्री परमस्य वासः सूक्ष्मं सावित्रं स्वयमादधान सावित्ररूपं परमं सुपुण्यं स्वाहा। यः पुण्डरीकः परमान्तरात्मा कम्राङ्गरूपं कमलं दधार सरसे रसाय स्वाहा। रयीणां पतिं बृहन्तं रारागमुक्तं गुरुं सनीकं तं रायो रूपं रयिभूतभूतं रयिमत्सुरमित्रे स्वाहा। राजां पतत्रे रयिमादधात्रे रायो बृहन्तं रयिमत्सुपुष्टा राराजिमन्तं रतये रमन्तं तं बिम्बवन्तं ककुदाय भद्रे स्वाहा। अष्टमोऽनुवाकः। यत्सारभूतं सकलं धरित्रं मोदप्रायेणानुभूतमनुविद्धम् सूक्ष्मः सुरेशः सकलं बिभर्ति तस्मै सुरेशाय सकलं सुपुण्यं स्वाहा। फलो वा एष लोकानामजरो महात्मा विश्वं यः पाति विमलो मलाख्यः तस्मै वरत्रे वरदस्य पुष्ट्यै स्वाहा। धूर्णो वहन्तां रतये रमन्तां पुंभूतिमन्तः समयः सुषुम्ना अम्राजिमन्तं सकलस्य गुप्त्यै स्वाहा। विश्वं बिभर्षि प्रसुरोरुदन्तं सम्राजिमन्तं सकलं प्ररूढं स नो वितत्य प्रहिणोतु पत्रे स्वाहा। सोवास्वरूपः समदृक्समग्रो विधुदन्तु धन्यो विधदत्पदं वा वियति प्रकाशं बृहते रुहेण तं बिम्बवन्तं समदं समग्रं स्वाहा। भूर्भुवं वा भुवो वा सुवो वा किञ्चित् स्वनन्तं सुषुवे समस्तं सर्वस्य दातारमजरं चरित्रे स्वाहा। दाक्षायण्यां प्रसृतं समस्तं सङ्कोचयित्वा सकलं वितानं संवासयन्मे सकलं वरिष्ठं तस्मै प्रजेशाय धुरन्धराय स्वाहा। आशा समस्ता प्रतरन्वन्तस्तांस्तावसेद्या कमला समस्ता सा मे गृहे वा समधत्त पुष्टिग् स्वाहा। यो जङ्गमानां सकलं बिभर्षि सर्वं वियत्वा विचरेत शक्ष्यन् तन्नौर्जलेव पुष्यन्त्यजस्रं स्वाहा। यो वा दशानां प्रसृताः समस्ता स्तांस्तान् दधाना समयात् सबीजाः शब्दातिरिक्त्यै स्वबलं बलाय स्वाहा। नवमोऽनुवाकः। चत्वारो दोषा प्रहरन्ति यस्य सर्वस्य गोत्रे सरसा यथाम्ने सोमस्य पुण्यं रयिमत्प्रवृद्ध्यै स्वाहा। वक्षो वसत्यस्य वरां वरिष्ठं वाकं दधानाववृधे समस्तं तस्मै वरिष्ठाय वरप्रवृद्ध्यै स्वाहा। अणोरणीयान्महतो महीयानात्मा गुहायां निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुप्रसादान् महिमानमीशग् स्वाहा। विष्णुर्वरिष्ठो वरदानमुख्यो यो विश्वर्षीं ध्यायन् कुर्वन् विश्वं हि सत्यदत्तमत्र तद्विष्णवेया प्रभविष्णवेया अमितं भरत्रे स्वाहा। अब्जोजुषन्तः प्रवदत्पदन्तः पूम्बूपुषन्तः पुनर्यप्रवाळः कङ्कञ्जनित्रे समतेजसं ते स्वाहा। मामात्मगुप्तां वहते स्म भूत्यै तां राजिमन्तां सुधूर्धूरयन्तीं धूरसि ध्रुवाय स्वाहा। यञ्चिन्तयन्तो निगमान्तरूपं यं विश्वरूपं परमात्मरूपं तं विन्दमानां सकलं व्रजन्तीं तन्देवमुख्यं सुरतं भवाय स्वाहा। पुण्याञ्च पुण्यः पुरुषे पुरत्रे तां राजिमन्तां निशिचोदितानां विदधाति पुष्ट्यै हरं पराय स्वाहा। सोनो भूतो यो वामृतात्मा सुपुष्टिमस्मत्पितरं पवित्रं सोनोऽस्तु भूत्यै कमलावराय स्वाहा। सत्त्वेव नित्यं सकलाः समूर्तय सरतास्त्वनन्ताः तेजीजयन्तो वियति क्षयाणां तत्तत्सवित्रे हरते हराय स्वाहा। दशमोऽनुवाकः। यागावरिष्ठा सहसूर्धरित्री वसुं वसुं वै वसुनीह भद्रा रेरीजयन्तो रजतं रजते स्वाहा। वायुरन्तरात्मा वहति समस्तः स पुण्यदेवेति स सूरिमुक्तः। सूरिः सुराणां सुरसोऽप्यसुन्द समूह्य देवाय वरदाय पित्रे स्वाहा। सर्वोपरिष्टादधितिष्ठतात्मा यस्योपरिष्टात् परमः स मुक्तः तन्नीरजन्तमनुसम्पराय स्वाहा। तमः सर्वभूतमधुनोद्वरेण्यस्तं सत्त्वरूपं सकलं प्रकाश्य सङ्केशयन् सृष्टिनिमित्तयेय तस्मै परं ब्रह्मणे परं ज्योतिषे स्वाहा। ज्योतिर्ज्योतिषां ज्योतिरोजो बलं सत्त्वं सत्त्वात्मकं संज्योतिरित्थं तस्मै सूक्ष्मसूक्ष्माय तेजसे स्वाहा। सत्त्वं सत्त्वात्मकं वारजो रजस आत्मकं तमस्तमस आधारः सा कृतं तन्निरीश्वरमीश्वराय स्वाहा। अनिर्भिन्नं यस्येदमासीदासीदुदगमात्मकं यस्योदावोधनर्थमुच्छमुच्चैरुरुगाय स्वाहा। यस्येच्छा लोके वा प्रजायतिर्लोके यन्नैवासीत् तन्नैवासीत् यद्वा सञ्जातं यत्सर्वमीशमीशिषे स्वाहा। यो वेदादिः परमः परो ब्रह्मा त्रिमात्रस्त्रयीमूर्तिकः शब्दः शब्दातिगः परं ब्रह्मणे परं ज्योतिषे स्वाहा। यो वा व्यक्तं सकलं प्रवृद्ध्यै यदिदं सर्वमासीत् सानन्दं सा कृतं तं हरं पराय स्वाहा। एकादशानुवाकः। यो वा भूतेर्भूतिरासीत् सा वानन्दं प्रत्यानन्दं सञ्जुषन् वृजामि सत्यं सत्याय स्वाहा। सत्यः सत्यस्थः सत्यलोकस्थः सत्यं सञ्जनित्रमासीत् सत्यं सत्याय रंहसे स्वाहा। ऋतकुं सत्यममितं पुराणमादिञ्जनित्रम् अमृतं सुरेन्द्रम् सञ्ज्योतिषां जुषमाणं जुषस्व स्वाहा। अम्राजिमन्तं सकलस्य गुप्तिं सोमे जुषन्तममृतं बिभर्ति रयिमत्सुपुष्टिं गुणवन्तमत्र तस्मै सुपुण्याय वरदाय पित्रे स्वाहा। मामात्मगुप्तां सत्त्वस्य सर्वस्य वितानरूपां सञ्जूजुषन्तीं परमां पवित्रां सन्तारयन्तीं स्वयमप्रमत्तां संयोजयित्रे वरदाय पित्रे स्वाहा। भव्याय मौनिवर्याय परिपूताय वाग्मिने योगप्रभासमेताय श्रीमद्विघनसे नमः। लक्ष्मीवल्लभसङ्कल्पवल्लभाय महात्मने श्रीमद्विघनसे भूयात् नित्यश्रीर्नित्यमङ्गलम्। नारायणं सकमलं सकलामरेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृग्वत्रिकाश्यवमरीचिमुखान् मुनीन्द्रान् सर्वानहं कुलगुरून् प्रणमामि मूर्ध्ना। हरिः ओम्।